तत्पणिलसङ्काशं त्रिनेत्रं पञ्चवस्त्रकं गङ्गाधरं द शभुजम् सर्वाभरणबोधिकम् एलग्रीवं च गाङ्गाङ्कं चाभरण्यमभयप्रदं व्याग्रचर्मोत्तरे यञ्चाभरण्यमभयव्रतम् कमण्डल्वोत्राणां धारिणं शूलपाणिनम् ज्वलन्तं पिण्डला सम्यक् ततो यजनमारवेत् ॐ मां रक्षन्तु यजमान् रक्षन्तु सर्वेषां महाभक्ताजनानां रक्षन्तु ॐ शं नो मित्राशं वरुणः शं न भवत्पर्यमः शं न इन्द्रा बृहस्पतिः सेनायो त्वमेव प्रत्यक्षम् ब्रह्मासि त्वामेव प्रत्यक्षम् ब्रह्म वरिष्यामि श्रम् वदिष्यामि सत्यं वदिष्यामि तन्मा भवतु तद्वक्तारभवतु